अथ श्री प्रथमोऽध्यायः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथम चरित्र पाठे विनियोगः। आनम् ओम खड्गं चक्रगदेषु चाप परिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामास्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डे उवाच सावर्णिः सूरतनयो यो मनः कथ्यते ष्टमः निशामय तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तरादिपः स बभूव महाभागः सावर्णस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रान् वौरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धं मतिप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे कोलाविध्वंसिविर्जितः ततः स्वपरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगव्याजेन हृतसौम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनम् स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरस्तस्मिन् मुनिवराश्रमे सोचिन्तया तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितां पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैस्तैर्सद्वृत्तैः धर्मतः पाल्यते न वा न जाने सा प्रधानो मे सूरहस्ति सदा मदः मम वैरीव संयातः कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्यशीलस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्रासमाभ्यासे वैश्यमेकं ददर्श सः सा पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकरणवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यः प्रश्रयावनृतो नृपम् वैश्योवाच समाधरिणां वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम् प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतम् कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच अयि निरस्तो भवां लुब्धैः पुत्रदारादिविर्धनैः तेषु किं भवतः स्नेहमनुवदनाति मानसम् वैश्योवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न वदनाति मम निष्ठुरतां मनः
ऐसन्तज्य प्रतिस्नेहं धनलुब्धैर्निराकृतः पतिस्वजन हार्दं च हार्दीते स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वभुबन्धुषु तेषां कृते निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्वतेषु प्रीतेषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समादरनाम वैश्योऽसौ स च पार्थिवसप्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रुर्वैश्य पार्थिवौ राजोवाच भगवस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय येन मे मनसा सुचित्ताय यत्ततां विना मम त्वं गतराजस्य राजाङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भ्रष्टैस्तथोज्जितः स्वजनेन च सन्तस्ते सुहार्दि तथाप्यते एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम कृष्णमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य चाववत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयस्य महाभागा याति चैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किं तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणाम् मनुष्याणां च यत्तेषां तुल्यमन्यत् तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गान् छावचक्षुषु कळमोक्षात् तान् मोहात् पीडमानान्नपि क्षुधा मानुषा मनुजव्याघ्र साविलासाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवान् कायि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्यास्य किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णोर्जगत्ते कारणवीकृते आस्तीरशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकरणमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सा नाभिकमले विष्णोः स्तुतो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावियोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरे हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्तुतिसंहारकारिणीं निद्रां भगवतीं विष्णोरतलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः सुरात्मिका स्वधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता
अर्धमात्रास्तथा नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदनी चक्रिणी तथा शङ्खिनी चापनी बाणा भुसुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्येव स्तुति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिदस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्यो जगत् सोऽपि निद्रावसन्नीतः कास्त्वं स्तोतु महेश्वरः विष्णुः शरीरग्रहण महिमीसा नयेव च कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैश्वैरुदारैर्देवि संस्तुता मोहायितौ दुरादर्शा वसरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रस्य नासिकाबाहुर्हृदये व्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सा ददृशे च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्त्वं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पंचवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तौ ब्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्यावपि किमन्येन वरेणात्र एतावद्धीवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोकिताभ्यां गदितो भगवान् कमलेक्षणः आवां जहीन यत्रोर्वी सलिलेन परप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ओम। जय जय श्री मार्कंडे पुराणे सावर्णी के मनमंत्रे देवी महात्म्ये प्रथमोऽध्यायः। ओम मध्यम चरित्रस्य विष्णुर्षिः महालक्ष्मणदेवता उष्णच्छन्दः शाकाम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यम चरित्र पाठे विनियोगः। ध्यानम् ओम अक्षाश्रेक्पर्शुं गदेषु कुलशं पद्मं धनुस्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजं घण्टां सुराभाजिनं शूलं पाशु सुदर्शने च ददतीं हस्तैः प्रसन्नाननां सेवे सैरिव मर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ओम ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेश्वराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यै देवसैन्यं पराजितं जित्वा च सकलान् देवा निद्रोऽभून् महिषासुरः
ततः पराजिता देवाः पद्मियोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवा विभवविस्तरम् सूरेन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांसा स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे देनदेवगणावुभि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वं ममरारि विचेष्टितम् शरणं वः प्रपन्नः स्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटे कुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजा तश्चक्रं संगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तद्भून्नारी व्याप्तलोकत्रयं तुषा यदभूच्छाम्भवं तेजस्तेनाजायत तन्मुखम् याम्येन चाभवान् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरुनितम्बस्तेजसा भवा ब्राह्मणस्तेजसा पादौ तदङ्गुल्योर्गतेजसा वसूनां च कराङ्गुल्य कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः राजापत्येन तेजसा नयनत्रितयं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्दयोस्तेजः श्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशि समुद्भवाम् तां विलोक्यमुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य सुचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशिनः मारुतो दत्तवांश्चापं बाणपूणे तते सुधी वज्रमिन्द्रः समुत्पाद्य कुलिसादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावदाद्गजात् कालदण्डाद्दमोदण्डं पासां चाम्बूपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलम् समस्तरोमकोपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हारमजिरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटिकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रेवायकमनुमुत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वाङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्येकरूपाणि तदा वेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्यूरसि चापराम् आददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सूर्यापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै दत्ते यः प्रथमीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्यहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायताति महता प्रतिशब्दो महानभूत् चुक्षुभो सकलालोकाः समुद्राश्च जकम्पिरे चचाल वसुधाचेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामुचुः सिंहवाहनीम् तुष्टुपुरमुनयश्चैनां भक्तिनम्रार्तमूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः आहा किमेतदिति क्रोधा भास्य महिषासुराः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः
सददर्श ततो देवीं व्याप्तलोकत्रयां तुषा पादाक्रान्ता नतपुवं किरीटोल्लसिताम्बरां क्षोभिताशेषपातालां धनुर्जानिः स्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम् ततः प्रवृत्ते युद्धं तया देव्या सुरद्विषाम् शास्त्रास्त्रैर्बहुधा मुक्तिर्रादीपितदिगन्तरम् महिषासुरसेनानिश्चुक्षुराख्यो महासुरः युयुधे चामरस्यन्य चतुरङ्गबलान्वितः रथानामयुतैः षड्भिर्रुदग्राख्यो महासुरः अयुद्धतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसुलोमा महासुरः अयुतानां शतैः षड्भिर्बाष्कलो युयुधे रणे गजबाजी सहस्रौघे रमेकैः परिवारितः व्रतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिर्तायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहयैर्वृताः युयुधे संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुराः तोमरैर्भिन्द्रिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधु संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्चिक्षुपुः शक्तिः केचित्पाशास्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोदुतशठो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्वहुतासनः निःश्वासान्मुमुचेयाश्च युद्धमाना रणेऽम्बिका तयैव सद्यः सम्भूता गणाः शतसहस्रशः युयुधस्ते परशुभिर्विन्दिपालासुपट्टिशैः नाशयन्तोऽसुरगणां देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगान् महासुरान् पातयामास चैवान्यान् घण्टासुन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यनकर्षयत् केचिद्दुदाकृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुविसेरते बेमुश्च केचिद्रुधिरं मुसलेन वृषं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः सरौघेण कृताः केचिद्दृढाजिरे सेनानुकारिणः प्राणान् मुमुच्च स्त्रीदशार्दिनाः केशाश्चित् बाहवश्चिन्न छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्गवास्त्वपरे पेतुरोर्व्यां महासुराः एका वावक्षिक्चरणाः केचिदेव्या दुधाकृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धा छिन्नशिरसः खड्गशक्तष्टिपाणयः तिष्ठतिष्ठेति भासन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा आगम्या सा भवात् तत्र यत्राभूत्स महारणा सौणितौघा महानद्या सद्यस्तत्र प्रतिष्ठुभुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महास्यन्यमसुराणां तथाम्बिका निन्नेचयं यथा वह्निस्तृणदारु महाचयम् स च सिंहो महानादमुत्सृजन्दुतिकेसरः शरीरेभ्योमरारीणामसूनिव विचिन्वति देव्या गणेश तैस्तत्र कृतं युद्धं महासुरैः
यथैषां तुत्सुर्देवाः पुष्पवृष्टिमुचो दिभिः। ओम जय जय श्री मार्कंडे पुराणे सावर्णिक मन्वन्तरे देवी महात्म्ये द्वितीयोऽध्यायः। भानुसहस्रकान्तिमरुणाक्षौमां शिरो मालिकाम् रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिम्बरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसत् वक्त्रारविन्दस्त्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रवीन्द्रस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमविलोक्य महासुरः सेनानिश्चक्षुरः कोपाद्ययो योध्यमथाम्बिकाम् स देवीं सर्वर्षेण ववर्ष समरे सुरः यथा मेरुग्रे शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव सरोत्करान् जगान् तुर्गान् बाणैर्यन्तारं चैव वाजिनाम् चिच्छेद चादनु सद्यो ध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमासुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अव्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफालनपनन्दन ततो जग्राह शूलं सा कोपादरलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्यं महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुच्यत तच्छूलं सतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चामरस्त्रीदशार्दिनाः सोऽपि शक्तिं मोचाथ देव्यास्तामम्बिकाद्रुतम् हुङ्काराभियतां भूमौ पातयामास निःस्पृभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साञ्चिनात् ततः सिंहासमुत्पत्य गजगुम्भान्तरे स्थितः बाहुयुद्धेन युहदे तेनोच्चैस्त्रीदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान् महीगतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिविर्हतः दन्तामुष्टिस्थलश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् वास्कलं भिन्निपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी विडालस्यासि नाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरीर्निन्ययमक्षयम् एवं सञ्चीयमाणे तु सुसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् काश्चित् तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताङ्गिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रथमानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरच्छुन्यमहीतलः शृङ्गाभ्यां पर्वतानुच्चाश्चिक्षेप च ननाद च वेगभ्रमाणविच्छुन्ना महितस्य वशीर्यत लाङ्गुलेनाहतश्चाब्धि प्लावयामास सर्वतः धृतशृङ्गविन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः सतसो निपेतुर्नभसोचलाः
इति क्रोधसमाद्यामातमापतन्तं महासुरम् दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा छित्त्वा तस्य वैपासं तं बबन्ध महासुरम् तत्याजमाहि संरूपं सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत् तस्याम्बिका शिरः छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेद सायकैः तं खड्गचर्मणा सार्धं ततासोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च करतस्तु करं देवी खड्गेन निर्क्रन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमम् पपौ पुनः पुनश्चैव जहासारणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितास्तेन चूर्णयन्ती सरोत्करैः उवाच तं मदोद्धूत मुगुरागाकुलाक्षरम् देव्योवाच गर्ज गर्ज क्षणं मूढ मधुयावत् पिबाम्यहम् मया त्वयेह तैत्रेव गर्जयन्त्यासु देवताः ऋषिरुवाच एवमुक्ता समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरच्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशत प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुबुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नृतश्चाप्सरोगणाः। ओम जय जय श्री मार्कंडेय प्राणेशावरणी के वनमंत्रे देवी महात्म्य नाम के तृतीयोऽध्यायः। ध्यानम् ओम कालाभ्रावां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खां चक्रं कृपालं त्रिशिखमपि करैरोद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रदश परिवृतां सेवितां सिद्धिकामैः। ओम ऋषिर्वाच सक्रादयासुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुभुः प्रणतिनं रसिरोधरान् सा वाग्भिः प्रहर्ष पुलकोदमचारुदेयः देव्या यया तदमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामाम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नताः स्म विदधातु शुभानि सा नः। यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या स्त्रीः स्वयं सुकृतिनां भवने स्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नता स्म परिपालय देवि विश्वम्। किं वर्णयामि तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी
स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुर्विचिन्त्य महाव्रता त्वामभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्ते समस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलैर्यजुषां निधानामुद्गीतरम्यपदपाठवतां च साम्नाम् देवी त्रयी भगवती भवभावनाया वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरिशङ्गा श्रीः कैटवारहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहा सममलं परिपूर्णचन्द्रा बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रकुटीकरालमुद्दच्छसाङ्गसदृशच्छवियन्य सद्यः प्राणान्मुमोच महस्तस्तदीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतानीतं बलं सुविबलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्माणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेष जन्तो स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्र एविर्हते जगतुपैति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्टैव किं न भवति प्रकरोति भस्मा सर्वासुरा नरिषु यत्त्वहिणोऽसि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकरविस्फुरणस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंसुमदिन्दुखण्डा योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथेतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्त्रहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव तया त्वयेथ्यम् केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समननिष्ठुरता च दृष्ट्वा त्वय्येव देवि वरदेव वनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणा भयमप्यपास्तामस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पायि नो देवी पायि खड्गेन चाम्बिके घण्टासुनेन न पायि चापज्ञानीसुनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मास्तथा भुवम् खड्गशूलगदादीनि यानि शस्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः स्त्रीदशैर्दिव्यैः धूपैस्तधूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्योवाच
ब्रियतां त्रजदाः सर्वे यदस्मत्तो विवाञ्छितम्। देवा ऊचुः भगवत्प्राकृतं सर्वं न किञ्चिदवशिष्यते। यदयं निहता शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी। संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः यश्च मर्त्यास्तवेरे विश्वांस्तोषममलानने। तस्य वित्तर्धि विभवैर्धन्दारादिसम्पदां वृद्धये तत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगर्थोऽर्थे तथात्मना तथेत्युक्ता भद्रकाली बभूवान्तर्हिता नृप। इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्तत्रयहितैषिणी। पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मयाख्यातं यथावत् कथयामि ते। ह्रीं ओम जय जय श्री मार्कंडेय पुराणे सावरणी के और मंत्रे देवी महात्म्य नाम के चतुर्थोऽध्यायः। पंचमोऽध्यायः। ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ओम घंटाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलस चीतांशुतोल्यप्रभां गौरी देहसमुद्भवां त्रिजगता माधारभूतां महा पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनी। ओम क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यां मसुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागश्च हृतामदबलाश्रयात्। तावेव सूर्यतां तद्वदधिकारां तथेन्दवं कौवेरमथयाम्यं च चक्राते वरुणस्य च। तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः। हृताधिकारास्त्रितसा ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संसमरस्य पराजितां। तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः। इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतिष्ठुबुः। देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृताम्। रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योतिष्णायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः। नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्यविधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृष्णामेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः स्ववेतुरीश्वरी शुभानि भद्राण्यविहन्तु चापदः। या साम्प्रतं चोद्वतदैत्यतापितै रश्माविरीसा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जानव्यान् पुनन्दन। सा ब्रवीतान् सुरान् शुभ्रूर्भवद्भिः स्तूयते त्रिका शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा। स्तोत्रं ममेतत् क्रियते शुम्भदैत्यनराकृतैः देवैः समेतैः समरेण शुम्भेन पराजितैः। शरीरकोशाद्यस्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततो अम्बिका परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भन शुम्भयोः। ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ति हिमाचलम्। नैव तादृक्क्वचिद्रूपं दुष्टं केनचिदुत्तमम् ध्यायतां काप्यशौ देवी गृह्यतां चासुरेश्वर। स्त्रीरत्नमतिर्चार्वङ्गी दोत्यन्ति सत्तुषा सा तु तिष्ठन्ति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजस्वादीनि वै प्रभु त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते ग्रहे। ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरश्चायं तथैवोच्चैस्त्रिवाहयः। विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गवे रत्नभूतमिहानीतं यदासीद्बोद्धसोद्भुतं। निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जलकिनीं जधौ चाब्धिर्मालाम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्त्रावितिष्ठति। तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्कान्तिदानाम शक्तिरीश त्वया हृता। पाशः सलिलराज्यस्य भास्तुस्तपरिग्रहे
निशुम्भस्याब्धिजातश्च रसमस्तारत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्यहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्यगृह्यते ऋषिरुवाच निशम्भेति वचः शुम्भः सा तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं तया लघु सा तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवीं तां ततः प्राह सलक्षणं मधुरेयाग्र दूतौ वाच देवी दैत्येश्वरः शुम्भस्त्रैलोके परमेश्वरः दूतोऽहं प्रसितस्तेन तत्कासमिहागताः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिता किल दैत्यारिः सा यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावसानुगाः यज्ञभागानहं सर्वानुपश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमदनोद्भूतं मस्वरत्नं ममामरैः उच्चैः श्रवसंसज्ञं तत्प्रणीपत्समर्पितम् यानि चान्यानि देवेषु गन्धर्वे पूर्गेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम् सा तमस्मानुपागच्छ यतो रत्नभुजो वयम् मा वावमानुजं वापि निशुम्भमुरुविक्रमम् भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमेश्वर्यमतलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिगृह्यतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रां यदीदं धार्यते जगत् देव्योवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं तत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं विपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतौ वाच अवलिप्तासि मेव त्वं देवी ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमातिष्ठदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तथुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखम् सा त्वं गच्छ मयोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणबृहद्दूता गौरवामागमिष्यसि देव्यो वाच एवमेतद्बली शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि प्रतिज्ञा मे यद् न लोचिता पुरा सा त्वं गच्छ मयोक्तं ते यतेतत् सर्वमादृताः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् ओम जय जय श्री मार्कंडे पुराणे सावरणी के मनमंत्रे देवी महात्म्ये नाम के पंचमोऽध्यायः। षष्ठोऽध्यायः ध्यानम्। ओम नागाधीश्वरविष्टरां फणिफणोत्तम सोरुरत्नावली वास्वादेहलतां दिवाकरनिभां नेत्रत्रयोद्भासिताम् माला कुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्णवचो देव्याः सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचनासु त्वं सुसैन्ये परिवारितः
तमानयवलाद्दुष्टां केशाकर्षणविह्वलाम् तत्परित्राणदः कश्चिद्दतीवो तिष्ठते परः साहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेन ज्ञाप्यस्तथा शीघ्रं सदैत्यो धूम्रलोचनः वृतः षष्ठासहस्राणामसुराणां द्रुतं ययौ सा दृष्ट्वा तां ततो देवीं दुहिनाचलसंस्थितां जगादोच्चैः प्रियाहीति मूलं शुम्भनिशुम्भयोः नाचेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्यस्यां मे स केशाकर्षणविह्वलाम्। देव्योवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्यसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारणैव तं भस्म सा चकाराम्बिका ततः अथ क्रुद्धं महास्यन्यमसुराणां तथाम्बिका बवर्षसायकस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततोऽधुत्सटः कोपात् कृत्वा नादं सुभैरवम् पपातासुरसेनायां सिंहो देव्याः स्ववाहनाः कांश्चित् करप्रहारेण दैत्यनाशेन चापरान् आक्रम्य चाधरेणान्यान् सजगान महासुरान् केशाश्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुदरं कोष्ठादन्येषां दुतकेसरः छडेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनम् बलं च क्षयितं कृष्णं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भा प्रस्फुरिताधरः आज्ञासयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशे स्वाकृष्य वध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यामतायां दुष्टायां सिंहे च विनिपातते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये नाम के षष्ठोऽध्यायः। सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे सुखकलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिसकलधरां वल्लकीं वादयन्तीं कल्लारावध्यमालां नियमितविलसत् चोलिकां रक्तवस्त्रां माताङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम्। ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययोरभ्युद्युतायुधाः दद्रशुस्ते ततो देवी मीसाद्यास्यां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं च गरुद्यताः आकृष्टचापासिधरेस्तथा नेतत्समीपगाः तथा कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मसीवर्णमभूत्तदा भ्रुकुटीकुटिला तस्य ललाटफलिका द्रुतम् कालीकरालवदना विनिष्क्रान्ता सिपासिनी विचित्रखड्वाङ्गधरा नरमाला विभूषणा द्वीपचर्मपरिधाना शुष्कमासातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरदिङ्मुखा सा वेगाना विपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयद तद्बलम् पार्णिग्राहाङ्कुशग्राहीयोद्घण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैः सरं सारथिना सह
निक्षिप्य वक्ते दशनैश्चर्वयन्त्यन्ति भैरवम् एकं जग्राह केशुषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहारुषा दशनैर्यमतथान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनाम् ममर्दा भक्ष्यच्चान्यान्नान्याश्चाताडयत्तथा असिना नियताः केचित् खड्वाङ्गताडिताः जगमुर्विनाशमसुरा दन्ताग्राभियतास्तथा छडेन तद्बलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डो विदुद्राव तां कालीमतिभीषणाम् सर्वर्षैर्महाभीमैर्भीमाक्षी तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राणि एकानि विस्मानानि तन्मुखम् बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जाहातीरुषा भीमं भैरववादिनी काली करालवक्त्रान्तरदुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं हम देवी चण्डमधावत गृहीत्वा चास्य केशेषु सरस्ते नासिनाच्छिनात् अथ मुण्डो विधावत्तां दृष्ट्वा चण्डं निपातितम् तमप्यपादयद् भूमौ सा खड्गावियतं रुषा हतशेषं तथा सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासामि श्रामभ्येत्य चण्डिकां मया तवात्रोपहर्तौ चण्डमुण्डौ महापशु युद्धयज्ञे शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यति। ओम जय जय श्री मार्कंडे पुराणे सावरणी के मनमंत्रे देवी महात्म्ये नाम के 7मोऽध्यायः। अष्टमो अध्यायः ध्यानम्। ओम अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीन चेताः शुम्भ प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुराशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि 50 सुराणां कुलानि वै 100 कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया। कालिका दौर्हृदा मौर्याः कालिकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु अज्ञया त्वरिता मम। इत्तज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुविव्रतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्वासुनैः पूरयामास्य धरणीगगनान्तरम्। ततः सिंहो महानादमतीव कृतवान् नृप घण्टासुनेन तन्नादमम्बिका चोपबृंहयत धनुर्जा सिंहघण्टानां नादापूरदिन्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तम निनादमुपसृत्य दैत्यसैन्यचतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः। एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः
शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा सार्कं खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंयतिः वज्रहस्ता तथैवेन्द्रे गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परे व्रतास्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी सा चाह धूम्रजटला मीशानं पराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छथ वलावले पादत चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवाः पिसते नवः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूती लोकेऽस्मिंस्ततः साख्यातिमागता तेऽपि श्रुद्धा वचो देव्याः सर्वाख्यातं महासुराः अमरसा पूरिता जगमुर्यत्कात्यायनी स्थिता ततः प्रथमे वाग्रे सरशक्तिरष्टिवृष्टिभिः ववर्षरुद्धतामरसास्तां देवी ममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरस्वधान् चिच्छेदलीलयाद्यामद्धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खड्वाङ्गपोथिताश्चारीं कुर्वती वज्रत्तदा कमण्डलूजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चकारो शत्रून् येन येन यस्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्या जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथिव्यां रुधिरौघप्रवर्षणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः बाराहमूर्ता नृपतश्चक्रेण च विदारिताः नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः सविदूत्या विदूषिताः पेतुः पृथिव्यां पतितास्ताशिखादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्टाभ्युपायैर्विवृधैर्नेसुरदेवारिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मात्रगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतस्तस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे सा गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रीशवज्रेण रक्तबीजमताडयत् कुलिसेना हतस्यासु बहुशुस्त्रावसोडितम् समुत्तस्थोस्ततो द्योधास्तद्रूपास्तत्पराक्रमः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीरबलविक्रमाः ते चापि युधस्तत्र पुरुषा रक्तसम्भवाः समं मात्रभिरत्युग्र शस्त्रपातातिभीषणम्
पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रितं सुरेश्वरम् वैष्णवी चक्रविन्नस्य रुधिरस्त्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी बाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् सा चापि गदया दैत्यः सर्वा एव हनत्पृथक् मात्रः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुभिः पपातयो वै रक्तौ घस्तेनासाञ्छतसोऽसुरः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तामासीत् ततो देवा भयमा जगमुरोत्तमम् तान् विष्णान् सुरान् दृष्ट्वा चण्डिका स्प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दुमहासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना वक्ष्यन्ति चरणे दतुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति वक्ष्यमाणास्त्वया चोग्रा नाचोत्पश्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजगानतं मुखेन काली जग्रहे रक्तबीजस्य सोडितं ततो सा वा जगानाथ गदया तत्र चण्डिकां नाचास्या वेदनां चक्रे गदापातोल्पिकामपि तस्याः तस्य देहात्तु बहुशस्त्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः ताश्च खादाथ चामुण्डा पपौ तस्य च सोडितं देवी शूलेन वज्रेण बाणैरसेभिरिष्टभिः जगान रक्तबीजं तं चामुण्डा पीतसोडितं स पपात महीपृष्ठे शस्त्रसङ्गसमाहताः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतलमवापुस्त्री दशा नृप तेषां मातृगणो जातो नर्ता शृङ्गदोद्धतः। ओम जय जय श्री मार्कंडे पुराणे सावरणी के मनमंत्रे देवी महात्म के नाम अष्टमो अध्यायः। नवमो अध्यायः ध्यानम्। ओम बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुसकलावरणं त्रिनेत्र मर्धाम्बिकेशमनिशं वपुराश्रयामि। ओम राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवदाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकार कोपमतलं रक्तबीजे निपातिते शुम्भासुरो न शुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रथस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्ध्वा हन्तुं देवीमुपाययुः। आजगाम महावीर्यः शुम्भोऽपि सौबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः सर्वर्षमतीवोग्रं मेघयोर्ववर्षतोः चिच्छेदास्तांश्चरस्ताभ्यां चण्डिका स्वसरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ। निशुम्भो निशतं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम्। निशुम्भस्यासु चिच्छेद चर्मचाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिच्छेदसोऽसुरः
ताम्यप्यस्य दुधा चक्रे चक्रेणाभिमुखा गताम् कोपाद्यमातो निशुम्भोऽथ शूलं जग्राह दानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् अविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैर्पातयत भूतले तस्मिन् निपतते भूमौ निशुम्भे भीमवक्रमे भ्रातर्यतीव संक्रुद्धः प्रेयौ हन्तुमम्बिकाम् सारथस्तथात्युच्चैर्गृहीत्य परमायुधैः भुजैरष्टाभिरतुलैर्वाप्यशेषं बभौ नभः तमायान्तं समालोक्या देवी शङ्खमवादयत् ज्याशब्दं चापि धनुश्चकारातीव दुस्सहम् पूरयामास ककवो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविदायिना ततः सिंहो महानादैस्त्याजिते भमहामदैः पूरयामास गगनं गां तथैव दिशो दश तथा काली समुत्पत्य गगनं क्षमताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासं शिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्तभिहितं देवैराकाशसंस्थितैः शुम्भे नागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति बह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनीस्वनो घोरो जितवान् वनीपते शुम्भमुक्ताञ्चरान् देवी शुम्भस्तत्प्रहिताक्षरान् चिच्छेद स्वशरैरोग्रैः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतम् सा तदाभियतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्रकार्मुकः आजघान शरैर्देवीं कालीं केसरिणा तथा पुनश्च कृत्वा बाहुना मयुतं धनुजेश्वरः चक्रायुधेन दितिश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकाश्चितान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तुं दैत्यसेना समावृतः तस्या पतत एवासु गदां चिच्छेद चण्डिका खड्गेन सितधारेण सचशूलं समाददे शूलहस्तं समायान्तं निशुम्भामरार्दनं हृदि बिभ्याद शूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निः श्रुतोपरः महाबलो महावीर्य तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोग्रं दंष्टाच्छुन्न शिरोधरान् असुरास्तास्तथा काली शिवदूते तथा परान् कौमारी शक्तिनिर्भिन्नाः केचिन्नेऽसुरमहासुराः ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे बाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः वज्रेण चेन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्वेने सुरसुराः केचिन्निष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ओम जय जय श्री मार्कंडे पुराणे सावरणी के मनमंत्रे देवी महात्म्ये नाम के नवमो अध्यायः। 10वां अध्यायः ध्यानम्। ओम उत्तप्त हेम रुचिरां रविचंद्रवन्नी नेत्रां धनुस्सरयुताङ्कुशपाशशूलम् रम्यैर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्
ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः वलावलेपादुष्टे त्वं मा दुर्गे गर्मवावः अन्यासां बलमाश्रित्य युध्यसे याति मानिनी देव्योवाच एकैवाहं जगत्यत्र द्वितीया का मम परा पश्येता दुष्टमय्येव विश्यन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मो रैकैवासी तदाम्बिका देव्योवाच अहं विभूत्या बहुभिः रिहरूपैर्यदा स्थिता तत्संहृतं मयैकैव निष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रवृत्ते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् सर्वर्षैः सितैः शास्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमद्भूयः सर्वलोकभयङ्करम् दिव्यानि अस्त्राणि शतशो मुमुचे यान्यथाम्बिका वभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तभिः मुक्तानि तेन चस्त्राणि दिव्यानि परमेश्वरी वभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः सरस्वतैर्देवी माच्छादयदसोऽसुरः सापि तत्कुपिता देवी धनुच्च्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण ताम्यप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत्तता देवी दैत्यानामधिपेश्वरः तस्या पतते एवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः सितैर्बाणैश्चर्मचार्ककरामलम् हताश्वा सा तदा दैत्या छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिकानि धनोद्यतः चिच्छेदा पततस्तस्य मुद्गरं निशतैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्गम्य वेगवान् सा मुष्टिं पातयामास्य हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभियतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्त च प्रगरयोर्चैर्देवी गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पातभ्रामयामास चिक्षेपधरणीतले सा क्षिप्तो धरणीं प्राप्य मुष्टिमुद्गम्य वेगितः अभ्यधावत् दुष्टात्मा चण्डिकानि धनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सा गतासु पपातोर्व्यां देवी शूलाग्रविच्छितः चालयन् सकलां पृथिवीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगस्त्वास्तमतीवाप निर्मलं च भवान्नभः उत्पातमेघाः सोल्गाये प्रागासंस्ते समं ययुः सरितो मार्गवान्यस्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयस्तथैवान्ये नृतश्चाप्सरोगणाः बभुः पुण्यास्तथा वाताः सुप्रभो भूद्दिवाकरः जज्जलुश्चाग्नियाशान्ताः शान्ता दिग्जनितस्वनाः। ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मनवंतरे देवी महात्म्ये नाम के 10वां अध्यायः। एकादशोऽध्यायः ध्यानम्। ओम बालारविद्युतमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीष्टिकरां प्रभजे भुवनेशीं
ॐ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावन्निपुरोगमास्ताम् कात्यायनीं तुष्टपुरुष्टलावाद्विकासवक्त्राब्जविकासितासाः देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका मयि स्वरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वयेतदाप्यायते कृष्णमलङ्गवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रिया समस्ता सकला जगत्सु त्वयैकया पूरितमव्ययेतत् का ते स्तुतिः स्तव्य परा परोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणी नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोऽस्तुते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तुते हंसयुक्त विमानस्थे ब्रह्माणी रूपधारिणी कौसंभाक्षरिके देवी नारायणी नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोऽस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नगे कौमारी रूप संस्थाने नारायणी नमोऽस्तुते शंखचक्रगदा सार्गं गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोऽस्तुते गृहीतोग्र महाचक्रे दंष्टोद्धृतव वसुन्धरे वराहरूपिणी शिवे नारायणी नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्ये त्राणसहिते नारायणी नमोऽस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्तप्राणहरे चैन्द्री नारायणी नमोऽस्तुते शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महाराभे नारायणी नमोऽस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमोऽस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टे स्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोऽस्तुते मेधे सरस्वती वरे भूति बाब्रवीतामसि नियते त्वं प्रसीदेसे नारायणी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भये व्यस्त्रायिनो देवी ना दुर्गे देवी नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्ति दैत्यतेजांसि स्वनेना पूरया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानिव असुरास्त्रग्व सापङ्क चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् रोगानशेषा नपहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताराश्रयतां प्रयान्ति एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैरनैकैर्बहुदात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु च का त्वदन्या मम त्वगर्तेति महान्धकारे
बिभ्रामयत्ते तददीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयो दस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वम् विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोर्भीतेर्नित्यं यथा सुरवदाधधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयासु उत्पातपाकजनिताश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणाय वरं येन मनसेच्छत तं वृद्धं प्रयच्छामि जगतामुपकारकम् देवाऊचुः सर्वाबाधा प्रशमनं त्रैलोकस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरी विनाशनम् देव्युवाच वैवस्वतेन्तरे प्राप्ते अष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्याबुत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथ्वीतले अवतीर्य हनश्यामि वैप्रचित्तास्तु दानवान् वक्ष्यन्ताश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति ताड्मी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सत्तं रक्तदन्तिकाम् भूयश्च शतवार्षिक्ष्या मनावृष्टा मनाम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्यामि योनिजा ततः सतेन नेत्राणां निरीक्षिष्यामि यन्मुनिं कीर्तिष्यन्ति मनुजाः सताचीमीति मां ततः ततोऽहमखिलं लोकमात्मा देहसमुद्भवैः वरिष्यामि सुराः साकैरावृष्टे प्राणधारकैः शाकाम्भरीति विख्यातिं तदा यस्याम्यहं भुवि तत्रैव चावदिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोषन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा संख्येय षट्पदं त्रैलोकस्य हितार्थाय वदिष्यामि महासुरम् भ्रामरीति च मां लोकस्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरिसंशयम्। ओम जय जय श्री मार्कंडे पुराणे सावरणी के मनमंत्रे देवी महात्म्ये नाम के 11वां अध्यायः। 12वां अध्यायः ध्यानम्। ओम वेद्यो धाम समप्रभां मृगपते स्कंदस्थितां भीषणां कन्याभिकरबालखेटविलसा धस्ताविरासेविताम् हस्तैश्चक्रगदाशिखेटविशिखांश्चापं गुणं तर्जनीं बिभ्राणामनिलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ओम देव्युवाच एभिः स्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्य संशयम्। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये वक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। शत्रुतो न भयं तस्य
दस्युतो वा नराजितः न शस्त्राननतो योगात् कदाचित् संभविष्यति। तस्याममेतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा वक्त्या परं स्वस्तेनं हि तत्। उपसर्गानशेषास्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं समयेन्मम। यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममेतच्चरितमुच्चार्यं श्राव्यमेव च। जानता जानता वापि बलिपूजां तथा कृतां प्रीतिच्छिष्याम्यहं प्रीत्या बह्निहोमं तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममेतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममेतन्माहात्म्यं तथा चोत्पत्तयः शुभाः। पराक्रमं च युद्धेषु जायते निर्भयः पुमान् ऋपवः संशयं यान्ति कल्याणं चोपपद्यते। नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने। ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम उपसर्गाः समं यान्ति ग्रहपीडाश्च दारुणाः। दुःस्वप्नं च निवृद्धिष्टं सुसुप्नामुपजायते। बालग्रहाविभूतानां बालानां शान्तिकारकम् संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। दुर्वृत्तानामशेषाणां बलहानिकरं परम् रक्षो भूतपिशाचानां पठनादेव नाशनम्। सर्वं ममेतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्प्यार्घधूपैश्च गन्धदीपैस्तथोत्तमैः। विप्राणां भोजनैर्होमैः प्रोक्षणीयैर्हर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृतः सुचरिते श्रुते। श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तिनं मम। युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मिच्छ्रुते वैरीकृतं भयं पुंसां न जायते। युष्माभिः स्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तस्तु प्रयच्छन्ति शुभां मतिम्। अरण्ये प्रान्तरे वापि दावाग्निपरिवारिताः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः। सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः। राज्ञा क्रुद्धेन चाज्ञाप्तो वन्ध्यो वन्द्यगतोऽपि वा। आघूर्णितो वा बातेन स्थितः पोते महार्णवे। पतस्तु चापि शस्त्रेषु सङ्ग्रामे भ्रशदारुणे। सर्वा बाधासु घोरासु वेदना व्यर्दितोऽपि वा। स्मरन् ममेतच्चरितं नरो मुच्येत सङ्कटात्। मम प्रभावात् सिंहाद्या दस्युवो वैरिणस्तथा दूरादेव पलायन्ते स्मरत्तश्चरितं मम। ऋषिरुवाच इत्युक्ता सा भगवती चण्डिका चण्डविक्रमा। पश्यतामेव देवानां तत्रैवान्तरधीयत। तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा। यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः। दैत्याश्च देव्या निहते शुम्भे देवरिपौविधि। जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे। निशुम्भे च महावीर्ये शेषाः पातालमाययुः। एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम्। तयेतन्मोह्यते विश्वं सैव विश्वं प्रसूयते। सा याचिता च विज्ञानं तुष्टारिद्धिं प्रयच्छति। व्याप्तं तयेतत् सकलं ब्रह्माण्डं मनुजेश्वर। महाकाल्या महाकाले महामारी स्वरूपया
सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धि प्रदाग्रहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्राश्च मतिं धर्मे गतिं शुभाम्। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मनवंतरे देवी महात्म्ये नाम के 12वां अध्यायः। 13वां अध्यायः ध्यानम्। ओम बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशभराभीतिर्धारयन्तीं शिवां भजे। ओम ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी यदेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तयात्मेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः सा नराधिपः प्रणिपत्य महाभागं तं ऋषिं संस्थितव्रतं निर्विन्नोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुलिन संस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलेन देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणा चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यथाहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रा सृगुच्छितम् एवं समाराधयतो स्त्रीभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका। देव्योवाच यत्प्रार्थयते त्वया भूप त्वया चाकुलन्दन मत्तस्तप्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो बभ्रे नृपो राज्यमभिभ्रंश्यन् जन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं बभ्रे निर्विण्यमानसाः ममेत्यामिति प्राज्ञः सङ्गविच्युतिकार्यकम्। देव्योवाच स्वल्पैरहोभिनिपृते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतस्य भूयः सम्प्राप्य जन्मादेवाद्वस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोस्मत्तो विभाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथा विलसितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भवता मनुः एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भवता मनुः। क्लीं ओम ओम जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनमंत्रे देवी महात्म्ये नाम के 13वां अध्यायः।